जगदाजः अनगो विजयोजित विश्वयोनि पुनर्वशो उपेन्द्रो वामनक्रांशो अमोघस्तुतिरोजितः अतिरिन्द्रासङ्ग्रह सर्गो दितात्मा नियमो यमः वेजो मैत्री सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महासहो महाबलः महावत्सरमहावीर्यो महाशक्तिर्महादितिः अनिर्दिश्यवपो श्रीवाममेयां महाधृतिः महेश्वासो महीवर्त श्रीनिवासशाम्पतिः अनिरुद्धसुधानन्दो गोविन्दो गोविदाम्बतिः मनुचरितमनोहंसा सुवर्णो भोजगोत्तमः हिरण्यगर्भस्तपद्मनाभः प्रजापतिः अशो सर्वगेसिंहासन्दाता सन्निवासिरः अजो दुर्मखाशास्ता विशुदात्मा सुरारिः गुरुर्गुरुतमो धाम रत्नमराक्रमः निमिषो निमिषस्त्रभी वाचस्पतिर्वधारति अग्रनिग्रामहि श्रीमान्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपात् आगन्तनोन्वेत्तात्मा सम्प्रदा सम्प्रमर्दः अहसम्बत्सरो वह्निधनीधरः शुभप्रसादा प्रसन्नात्मा विश्वदृग्विश्वभुः शत्कर्ता सत्कृतः सद्भुर्षन्नारायणोरः शङ्खयो प्रमेयात्मा श्रीशासितगृष्टिः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदा सिद्धसाधनः विषायुषो विष्णुर्विषवर्मा विषोदरः वर्धनो वर्धमानश्च विवृत्तः शुद्धिसागरः सुभजोदरो भागी महेन्द्रो वसुः वसुः नैयरूपो प्रेतरूपः सुविष्टप्रकाशनः ओजस्तेजोदिनगर प्रकाशात्मा प्रतापनः वेदस्पष्टाक्षरो मन्त्रश्चन्द्रः सुरभास्करद्युतिः अमृताभ्योमानो शशबिन्दुः सुरेश्वरः ओषधं जगदस्येतु शतधर्मवराक्रमः भूतमभ्यवन्नाथा भवनः पावनः कामः कामकृतान्तः कामः कामभृतप्रभुः योगादिगतवर्तो नेकमायो महासनः कतश्चोग्रकरूपश्चाजितनञ्जनात् इष्टो विशिष्टशिष्टश्चाशिखण्डी नौषो मुदा क्रोधराक्रोधकृतकतः विश्ववामनमहीधरः अच्युता प्रतिदक्राण प्राणगोवासवाञ्जः अपामिदिरनिष्ठानामप्रतिष्ठितः स्कन्दस्कन्दरोधुर्यो वर्णो वायुवाहनः वासुदेवो बृहदवानो राजदेवो अशोकस्तारणस्तान शूरशौरिजनेश्वरः अनुगूढसुधावर्तो पद्मनिवेक्षणः पद्मनाभो रविन्दाक्ष पद्मगर्भ शरीरभृत महावीरो विद्यात्मा शादशो वरुणभुजः अतुलक्षरो भीमा समयज्ञो वेदहि सर्वलक्षणलक्षण्यो लक्ष्मीवासमृत्युञ्जयः वीक्षणो मार्गो हेतुरामोदरस्तः महेन्द्रो महाभागो वेगमानिवदासनः